ओम नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत् एकदा मुनिः सर्वे सर्वलोकिते रता सुरम्ये मुखारण्ये गोष्ठीं चक्रुर्मनोरमां तत्रान्तरे महातेजा व्यासशिष्यो महायशा सूता शिष्यगणैर्युक्तः समायातु हरिस्मरन् समायान्तं समालोक्य सूतं सहस्रार्धपारगम् नेमु सर्वे समुत्थाय सौकाद्याः सोपितान् सहसा भक्त्या मुनीना परं वैष्णवान् ननाम धर्मचिदाम्बरासने महाबुद्धेस्तेन दत्ते मुनिसत्तम उवाच सदेशो मध्ये सर्वे शिष्यगणैर्वृताम् तत्रोपविष्टं तं सूतं सौनको मुनि सत्तम बद्धाञ्जलिरिमां वाचमुवाच विद्यान्वितां सौनकुवाच महर्षि सूत सर्वज्ञां कलिकाले समागते दिनोपायेन भगवन् हरिभक्तिर्भवे नृणां कलौ सर्वे भविष्यन्ति पापकर्मपरायणा वेद विद्याविहीनाश्च तेषां श्रेयः कथं भवेत् कलौ अन्नगत प्राणा लोका स्वल्पायुखस्तथा निर्धनाश्च भविष्यन्ति नानापीडा प्रपीडिता प्रयास साध्यं सुकृतं शास्त्रे श्रूयते द्विज तस्मात् केऽपि करिष्यन्ति कलौ न सुकृतं जना सुकृतेषु विनष्टेषु प्रवृत्ते पापकर्माणि सर्वसा प्रलयं सर्वे गमिष्यन्ति दुराशया स्वल्पश्रमैरल्प पवित्रैरल्पकालैश्च सत्तमं तथा भवेन महापुण्यं तथा कथय सूचना तस्योपदेशका पुण्यं पापं वा कुरुते जना स तद्भागी भवेन मर्त्य इति शास्त्रे निश्चितं पुण्योपदेशी सदया कैतवैश्च विवर्जिता पापायन विरोधी च चत्वारः केशवोपमा ज्ञानं सम्प्राप्य संसारे जः परेभ्यो न गच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्ना एव नेक्षते ज्ञानरत्नैश्च रत्नैश्च परसन्तोषकृन्नरः स ज्ञेयं ज्ञेयः सुमते नूनं नररूपधरो हरिं व्रतेन तपसा किं वा प्राप्स्यते वाञ्छितं फलम् तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते त्वमेव मुनिः शार्दूला वेद वेदाङ्गपारग त्वद्वितेन हि भक्तान्यो ततस्त्वं व्यास शासितं श्रुतुवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणी तत् ततः समस्तभूतानां हितं वाञ्छसि सर्वदा शृणु शौनक वक्ष्यामि जत्वया श्रुतुमिच्छ्यते नारदेनैव मुक्तः सन् भगवान् कमलापति सुरर्षै तथैवाह तच्छृणुध्वं समाहितायति श्री स्कंदपुराणे नवाखण्डे श्री सत्यनारायण व्रत कथायां प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः एकदा नारदो योगी अनुग्रहकांक्षया पर्यटन विविधान् लोकान् मध्यलोकमुपागत तद्दृष्ट्वा जना सर्वे नानादुःखसमन्विता नानायोनिसमुत्पन्ना क्लेश्यन्ते पापकर्मभिः तेनोपायेन चैतेषां दुःखनाशो भवेत् ध्रुवम् इति संचित्य मनसा विष्णुलोकं नमः तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितम् विश्वासं देवदेवेशं स्तोत्रं समुपचक्रमे नारदुवाच समस्तेवां मनोन्नीता रूपायानन्द शक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वे कामादिभूताय भक्तानामार्तिनाशिने श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत श्रीभगवानुवाच किमर्थमागतोऽसि त्वंकिते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते नारदुवाच मर्त्यलोके जना सर्वे नानाशोकसमन्विता नानायोनिसमुत्पन्नाः क्लेश्यन्ते पापकर्मभिः तत्कथं समयेन्नाथ लघूपायेन सद्वद तत्सर्वं श्रोतुमिच्छामि कृपास्ति यदि ते मयि श्रीभगवानुवाच साधुपृष्ठं कृया वत्स लोकानुग्रहकाम्यया जत्कृत्वा मुच्यते मोहात् तच्छृणुष्व ते व्रतमस्ति महापुण्यं स्वर्गे भुवि च दुर्लभम् तब स्नेहान् मया विप्र प्रकाशी क्रियते धुना
सत्यनारायणस्येदं मृतं सम्यक् विधानतः कृत्वा सद्य सुखं भुक्त्वा परत्र मोक्षमालभेत् तच्छ्रुत्वा भगवद्वाक्यं नारद पुनरब्रवीत् नारदुवाच किं फलं किं विधानं च कृतं केन व्रतो मम तत् सर्वं विस्तरात् ब्रूहि कदा कार्याणि तद्व्रतं श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्य प्रवर्धनं सौभाग्य संततिकरं सर्वत्र विजयप्रदम् यस्मिन् कस्मिन् दिने मर्त्यो भक्ति श्रद्धा समन्वित सत्यनारायणं देवं यदे दुष्टो निशामुखे ब्राह्मणे बान्धवैश्चैव सहितो धर्मतत्परा नैवेद्यं भक्तितो दद्यात् स्वपादं भक्ष्यमुत्तमम् रम्भाफलं मृतं क्षीरं गोधूमस्य च चूर्णकम् अभावेशालि चूर्णं वा शर्करा च गुडं तथा स्वपादं सर्वभक्ष्याणि एकीकृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथं श्रुत्वा जनेषाम् ततः स बन्धुभिः सार्धं विप्रेभ्यः प्रतिपादयन् प्रसादं भक्ष्ये भक्त्वा नित्यगीतादिकं चरेत् ततस्तु स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां बन्धः सिद्धिर् भवेत् ध्रुवम् विशेषतः कलियुगे नान्योपायोऽस्य भूतले कथां सम्यक् प्रवक्ष्यामि कृतं येन पुराद्विजं कश्चित् काशीपुरीवासी धिक्रासीत् च निर्धन क्षुधा तृष्णा कुलो भूत्वा सततं रमते महिम् दूषितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रिय वृद्ध ब्राह्मण रूपासं प्रपच्छ द्विजमादरात् किमर्थं ब्रह्मसे विप्र महिं कृष्णां सुदुःखितं तत्सर्वं श्रोतुमिच्छामि तत्त्वदां यदि रोचते विप्रुवाच रामलोक दरिद्रोऽहं भिक्षार्थं रमते महिम् उपायं यदि जानासि कृपया कथय प्रभो वृद्ध ब्राह्मणुवाच सत्यनारायणो विष्णुर् वाञ्छितार्थ फलप्रदः कश्यपं द्विज शार्दूल व्रतमुत्तमम् यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विधानं च व्रतस्यास्य विप्राया भाष्य संगतं सत्यनारायणो देवस्तत्रैवान्तर्धीयत ततः प्रातः करिष्यामि व्रतं मनसि चिन्तितम् इति संचित्य विप्रोऽसौ रात्रौ निद्रां न चालभत ततः प्रातः समुत्थाय सत्यनारायण व्रतं कस्येऽहं च संकल्प्य भिक्षार्थमगमद्विज तस्मिन्नेव दिने विप्र प्रचुरं धनमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरन् सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव स द्विज श्रेष्ठो व्रतस्यास्य प्रभावतः ततः प्रभृतिकालं च मासि मासि व्रतं कृतम् सुदुवाच एवं नारायणात् देवात् प्रसङ्ख्यात्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात् व्रतं चेदत् यदा विप्र पृथिव्यां सञ्चरिष्यति तदैव सर्वदुःखं हि नराणां च विनश्यति इति श्रीसुन्दरपुराणे रेवाखण्डे श्रीसत्यनारायण व्रतकथायां तृतीयोऽध्यायः अथ तृतीयोऽध्यायं नारायणेनोक्तं नारदाय महात्मने मया विगदितं विप्र किमन्यत् कथयामि ते शौनकुवाच तस्माद् विप्र प्रथमकेन पृथिव्यां जर्जने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रदायते सुदुवाच शृणुध्वं मुनयः सर्वे तस्माद्येन कृतं मुभिः एकदा स द्विजवरौ यथा विभव विस्तरे बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यत यतस्मिन्नन्तरे काले काष्ठकेतुः समागतः बहिष्काष्ठं च संस्थाप्य विप्रस्य मन्दिरं जजौ तृष्णया पीडितात्मा स विप्रं दृष्ट्वा तथाविधम् प्रणिपत्यादिजं प्राह किमिदं क्रियते तया कृते किं फलमाप्नोति विस्तरात् ब्रूहि मे प्रभु विप्रुवाच सत्यनारायणस्येदं व्रतं सर्वेप्सिते प्रदं दुःखशोकादिशमनं सर्वत्र विजयप्रदं धनधान्य सन्ततिकरं सर्वेषां यक्षितप्रदं सस्य प्रसादान् मे सर्वं धनधान्यादिकं महत् ततस्तु काष्ठकर्ताति हर्षितः
अभोजनं प्रसादं च भुक्त्वा तं नगरं जजो सत्यनारायणं देवं चिन्तयन् स्थिरमानसः काष्ठं विक्रीय नगरे प्राप्यते चाद्य जद्गवम् तेनेव सत्यदेवस्य व्रतं सम्यक् करोम्यहम् इति संचित्य मनसा काष्ठं धृत्वा तु मस्तके जगामे नगरे रम्ये धनिनां यत्र संस्थिति तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवानसौ तथा प्रसन्न हृदया सुपक्वं कदलीफलं शर्कराघृत दुग्धं च गोधूमस्य च चूर्णकं प्रत्येकं च सपादं च गृहीत्वा स्वगृहं जजो ततो बन्धून् समाहूय चकार विधिवत् व्रतम् तद्व्रतस्य प्रभावेन धनपुत्रान्वितो भवत् हि लोके सुखं भुक्त्वा शान्ते सत्यगुरुं जजो पुनरन्त्याप्रवक्ष्यामि शृण्वं मुनि सत्तमा इति श्रेष्ठपुराणे रमाभद्रे श्री सत्यनारायण व्रतकथायां अथ चतुर्थोऽध्याय आसीदुल्कामुखो नाम नृपतिर्बलिनाम्बरः जितेन्द्रिय सत्यवादी जजो देवालयं प्रति दिने दिने नरं दत्त्वा द्विजान सन्तोषे अनुसुधि भारदातस्य प्रमुखा च रज सरोजवदना सती सत्यव्रतं भद्रशीला सिन्धुतीरे करोनुमुने एतस्मिन्नन्तरे तत्र साधुरेकः समागतम् वाणिज्यार्थं बहुधने रत्नाद्ये परिपूरितं नावं संस्थाप्य तत्तीरे जगाम तत्तं प्रतिं दृष्ट्वा तत्र व्रतं सम्यक् अप्रच्छक्रियान्वित साधुरुवाच किमिदं पुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं गुरुज तत् सर्वं श्रोतुमिच्छामि साम्प्रतं राजोवाच पूजनं क्रियते साधो विष्णोरतुल तेजसा व्रतं च स्वजनैः सार्धं पुत्रादि प्राप्यते मया प्रतिवाद ततो नत्वा राजानं मधुरं वच संगं कथय मे राजन् व्रतमेतद् करोम्यहम् ममापि सन्ततिर्नास्ति सत्यमेतद् ब्रवीम्यहम् ततो विधानतो राजा कथयामास तद्व्रतम् राज्ञो मुखाद् व्रतं श्रुत्वा परं हर्षं प्राप्तवान् ततो निवर्त्य वाणिज्यात् सानन्दो गृहे मागत भारदाये कथितं सर्वं व्रतं च सन्ततिप्रदम् तदा व्रतं करिष्यामि तदा मे सन्ततिर्भवेत् कस्मिंश्चित् दिवसे तस्य भारजा लीलावती सती गर्भयुक्तानन्दचित्ता भवद्धर्मपरायणा पुनः गर्भे ततो जाता बालिका चाति निर्मला दीने दीने भगमाना शुक्ल पक्षे जथा के सुतायाश्च दात कर्मादिकं जरन् नाना कलावती चेति तन्नाम करणं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वचः न करोति किमर्थं वै पुराजस्य प्रतिश्रुतं विवाह समये प्यस्या करिष्यामि व्रतं प्रिये इति भार्यां समाश्वास्य जगाम नगरं प्रति तदा कलावती कन्या वर्धिता पितृवेश्मनि विश्वा कन्यां गता साधुर्नगरे बन्धुभिः सह मन्त्रित्वा द्रुतं दूतं प्रेक्ष्यामस धर्मविता विवाहार्थं च कन्याया वरं श्रेष्ठं विचारयन् जनाज्ञप्तश्च दूतोऽसौ काञ्चनं नगरं यजो तस्मादेकं वनिपुत्रं समादाय गतो ईशा दृष्ट्वा तु सुन्दरं बालं वनिपुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परिदुष्टेन चेतसा दत्तवान् साधिपुत्राय कन्यां विधानतो भाग्यसातेन व्रतमुत्तमम् विवाह समयेऽप्यस्यास्तेन रुष्टो भवद्ये भुवि विभुवम् ततः कालेन क्रियता निजकर्म विशारदम् वाणिज्यार्थं गतः शीघ्रं जमात्रा सहितो वणिजे रत्नसारसुरे पुरे रम्ये गत्वा सिन्धु समीपतम् वाणिज्यं कृते साधु जामात्रादे श्रीमता सह पुरी निर्माय नगरे चन्द्रकेतुर्नृपस्य च एतस्मिन्नेव काले तु सत्यनारायण प्रभु व्रतप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् स्वप्रभृति कियत् कालं
भविष्यति। तस्मिन्नेव दिने राज्ञो धर्मादाय तस्कर तेनैव वर्षमना जाता पृष्ठदेशं विलोकयन् तेन दूतान् समाहूय निजमाज्ञां च दत्तवान्। तत्पश्चात् धावकान् दूतान् कृत्वा धितेन चेतसां धनसंस्थाप्य तत्रैव गतः शीघ्रं लक्षितः। ततो दूता समायाता तत्रास्ते सज्जनो वणिके दृष्ट्वा निधनं तत्र बद्ध्वा दूता वणिक्सुतो हर्षयुक्ता धावमाना समीपता लस्करो दूतमानीतो विलोक्याज्ञापाय प्रभु जनाज्ञप्तस्ततः शीघ्रं दृढं बद्ध्वा तुताबुभौ स्थापितव्यौ महादुर्गे कारागारे विचारयन् इति श्रीसुन्दरपुराणे रेवाखण्डे श्रीसत्यनारायण कथायां अथ पंचमोऽध्याय माया सत्यमस्य न श्रुतं च तयोर्वचः ततस्तयोर्धनं राज्ञा गृहीतं चन्द्रकेतुना तच्छापाचयोर्गेः भार्या च दुःखिता अभवत् चोरेण अपहृतं सर्वं गृहे जसे स्थितं धनम् आदिव्याधि समायुक्ता क्षुत्पिपासाति पीडिता अनचिन्तापरा भूत्वा भ्रमते च गृहे गृहे तथा कलावती कन्या भ्रमते प्रतिभासरम् एकस्मिन् दिवसे रात्रौ क्षुधार्था द्विजमन्दिरम् गत्वा पश्यति तत्र सत्यनारायणस्य च उपविश्य कथं श्रुत्वा वरं सम्प्रार्थ्यवाञ्छितं प्रसादं भक्षणं कृत्वा जजौ रात्रौ गृहं प्रति। ततो लीलावती कन्यां भर्त्सयामास तं गृहं पुत्री रात्रौ स्थिता कुत्र किन्तु न मनसि वर्तते द्विजालये व्रतं मातरदृष्टं वाञ्छित सिद्धिदम्। तथा श्रुत्वा कन्या का वाक्यं व्रतं कर्तुं समुद्यता ससुता सा वनिगे भार्या सत्यनारायणस्य च व्रतं हि कुरुते साध्वी बन्धुभिः स्वजनैः सह भर्तृं या मातरौ क्षिप्रमागच्छेतां निजाश्रमम् इति देवं वरं याचे सत्यदेवं पुनः पुनः अपराधं च भर्तुमे जामातु छन्दुमर्हसि व्रतेन तेन तुष्टोऽसौ सत्यनारायण प्रभु दर्शयामास स्वप्ने हि चन्द्रकेतुं विभूतमं मन्दनान् प्रातर वणिजो निपसतम देयं धनं च तत्सर्वं विधियुक्तं मृदं च जतं नो चेत् त्वां न शिक्षामि स्वराज्यधनपुत्रकम् एवमाभास राजानं ध्यानगम्यो भवत् प्रभु। तथा प्रभात समये राजा स्वजने सह उपविश्य सभा मध्ये प्रापौर्जनान् प्रति बद्धौ महाजनं शीघ्रं मोचयध्वं वनिसुतो इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनं समानीय निवेश्याग्रे क्रोचुस्ते विनयान्वित आनीतौ दो वणिकपुत्रौ मुक्तौ निगडबन्धनात्। ततो महाजनो नत्वा चन्द्रकेतुं निर्गौतमं संसमर्थौ पूर्ववृतां विस्मयाद् विह्वलौ राजा वणिकसुतो वीक्ष्य प्रोवाच सादरं वच देवात् प्राप्तं महद्दुःखमिदानीं नास्ति ते भयम् इदानीं कर्तुमुचितं सवर्कर्मादिकं च दत्तम्। ततो निपाज्ञया सर्वं नित्यकर्म समाप्य च शुक्लाम्बरधरौ शीघ्रं सभामध्ये समागतो सदा श्रीमान् स्वर्णरत्नविभूषणे पुरस्कृत्य वनपुत्रो वत्सा प्रणयन् भृशं पुराणीतं च जद्द्रव्यं द्विगुणीकृत्य दत्तवान्। प्रभाजगतो राजा गच्छ साधो निजाश्रमं राजानं प्रणिपत्याः गन्तव्यं तत्प्रसादतः इति श्रीसुन्दरपुराणे रेवाखण्डे श्रीसत्यनारायण कथायां पञ्चमोऽध्यायः। अथ षष्ठोऽध्यायः सुदुवाच यात्रां कृत्वा तदा साधु मङ्गलाचारपूर्विकां ब्राह्मणाय धनं दत्त्वा सहर्षं नगरं गजौ कियत् दूरे गते साधो सत्यनारायण प्रभु
जिज्ञासां कृतवान् साधो किमस्ति धर्मोत्तम ततो महाजनो मत्तो हेदया च प्रहस्य च कथं पृच्छति भो दण्डिना मुद्रां किं लब्धुमुद्मिच्छसि लतापत्रादिकं चैव स वर्तते तरणो मम निश्चलं च वचः श्रुत्वा सत्यं भवतु एवमुक्त्वा गतः शीघ्रं दण्डितस्य समीपतः गते दण्डिनी साधुश्च हृदे नित्य सदा निधान्तरं दृष्ट्वा विस्मयं परमं जयो लतापत्रादिकं दृष्ट्वा वर्धितो न्यापतद्भुवि लब्धसंयोगनिपुत्र तत् चिन्तानितो भवत् सान्त्वयन्तं वृतं साधोपन् वचनम् ब्रवीत् किमर्थं कुरुखे शोकं शापोरतं दत्तस्य दण्डिना शक्यते तेन सर्वं किं कर्तुं हर्तुं न संशयामि ततस्तच्छरणं जाहि वाञ्छितार्थं भविष्यति कामातुश्च दृष्ट्वा तु सादरं मया दुरात्मना देवा जदुक्तं जद्वचो नाथ दुःखं मे तथा परिहिता सर्वे समासारायि साधव मारुति मम पूजा बहिर्मुख मम गद्याय दुर्बुद्धिर्लब्धं दुःखं मुहुर्मुहुः तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यत साधुवाच त्वन्माया मोहिता सर्वे ब्रह्माद्यास्ते दिवौकस न जानन्ति गुणं रूपं तवाश्चर्यमिदं विभो मूढोऽहं प्राक्कथं जाने मोहितस्तव माजरा प्रसीद पूजयिष्यामि तथा विभव विस्तरे पुत्रं नित्यं संवृत्तिं पाहि मां शरणागतं श्रुत्वा सृष्ट्यादिकं वाक्यं परिदृष्टो जनार्दन परं च वाञ्छितं दत्त्वा तत्रैवान्तर्धीयत ततो शूलाभमारुह्य दृष्ट्वा रत्नादिपूरितं कृपया सत्यदेवस्य सफलं वाञ्छितं मम इति उक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधिं हर्षेण महता साधु प्रयाणश्च करो तदा नागं संवाय वेगेन स्वदेशं गमत्तदा ततो जामातरं प्राह पश्य वत्सपुरीं मम दूतं च प्रेक्षयामास निर्वित्तस्य रक्षकं ततो सुनगरं गत्वा साधुर्भार्गं विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा पत्राञ्जलिः सदा तटे तु नगरस्यैव जामात्रा सहितो वनिते आगतो बन्धुवर्गैश्च धनैर्बहुभिः सदा श्रुत्वा दूतस्य तद्वाक्यं महाहर्षजिता सती तद्भुजा गता ततः कृत्वा प्रोवाच गङ्गां प्रति प्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च प्रत्यज्य गता सापि पतिं प्रति तेन रुष्टः सत्यदेवो भर्तारं करणीं तथा स्वनित्य च धनैः सार्धं जले तस्मिन्न्यमन्यत जयत तथा कलावती कन्या नावलोक्य निजं पतिं सुखेन महता तत्र रुजं चाप तद्भुवि दृष्ट्वा तथा विधं कन्यां न दृष्ट्वा तत्पतिं तरिं भीतेन महता साधु किमाश्चर्यमिदं श्रुतिं विचिन्त्यमानास्ते सर्वे विस्माद् विह्वलां ततो लीलावती साध्वी दृष्ट्वा च विह्वला सती विललापाति दुःखेन भर्तारं चेदं ब्रवीत् इदानीं नो गिया सार्धं दृश्यो भूतलक्षितम् न जाने केन देवेन हेल्या चापहारितं सतदेवस्य माहात्म्यं किं वा ज्ञातुं न शक्यते इत्युक्त्वा विललापाथ तत्रक्षे स्वजनैः सह ततो लीलावती कन्यां क्रोडे कृत्वा रुरोध च ततः कलावती कन्या नष्टे स्वामिनि दुःखिता गृहीत्वा पादिकां तस्य अनुगन्तुं मनोरथे
कन्यायाश्चरितं दृष्ट्वा सभार्द सज्जनो वणिक अतिशोकेन सन्तप्तः चिन्तयामास धर्मविदाम् मितो हि सत्यदेवेन जमाता सत्यमाययाम् सत्यपूजां करिष्यामि यथा विभवदीश्वरे इति सर्वान् समाहूय कदयस्य समदोदकः नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः ततस्तुष्टः सत्यदेवो गगनादबलिनं प्रति जगाद वचनं चेदं तेन विद्यं चावमन्यत आगता स्वामिनं द्रष्टु मतो दृश्यो भवत्पतिं गृहं गत्वा प्रसादं च भुक्त्वा चायाति चेत् पुनः लब्धभर्तृ सुधा साधो भविष्यति न संशय ततस्तु प्राणं वाक्यं श्रुत्वा तदन्मण्डलात् शीघ्रं ददा तदा गृहं गत्वा प्रसादं प्रति गृह्य च अपश्यत् पुनरागत्य पतिनाभिजनेशः ततः कलावती दृष्टा जगाद पितरं प्रति एताद गृहं जामो विलम्बं कुरुखे कथं सश्रुत्वा कन्यका वाक्यं सन्तुष्टो बुधपनिक्षुतम् पूजनं सत्यदेवस्य कृत्वा बहुविधानता धनैर्बन्धुजनैः साधं जगाम निजमन्दिरं मासि मासि संक्रान्त्या पूजां कृत्वा यथाविधिं लोके शुभं भुक्त्वा चान्ते सत्यपुरं जजो अदचान्यत् प्रवक्ष्यामि शृणुध्वं मुनिः सत्तमः इति श्रीशृङ्गपुराणे रवागण्ये श्रीसत्यनारायण सप्तमोऽध्यायः राजा प्रजापालं तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखं पापसाम् एकदा स्वपनं गत्वा हत्वा बहुविधान् मृगान् आगत्य वटमूले च दृष्ट्वा सत्यस्य पूजनं गोपा कुर्वन्ति सन्तुष्टा नित्यगीतपरायणः राजा दृष्ट्वा तु दर्पेण नागतो ननामसाम् ततो गोपगणाः सर्वे प्रसादं निर्विसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वैर्यथेक्षितम् तत्प्रसादं परित्यज्य राजा दुःखं प्राप्तवान् तस्य पुत्रशतं नष्टं धनधान्यादिकं च गतं सतदेवेन तत्सर्वं नाशितं पुत्रशतं नष्टम् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अतस्तत्रैव गच्छामि तत्र देवस्य पूजनं मनसे दीपनिष्ठस्य ततो गोपालसन्निधिं ततो सत्यदेवस्य पूजां गोपगणेशां भक्तिश्रद्धान्वितो भूत्वा चकार विदुरान्वितः तस्य प्रभावेन धनपुत्रान्वितो भवत् इहलोके शुभं भुक्त्वा पश्चात् सत्यपुरं जजो इति श्रीशृङ्गपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां सप्तमोऽध्यायः करते हैं